एतस्य शरीरं गच्छति सोमगुं रसः रसो वरुणः एनं वरुणपाशेन गृह्णाति वरुणपाशेनेति वरुणपाशेन गृह्णाति सरस्वती वागग्नाविष्णो आत्मा अग्नाविष्णो विद्यग्नाविष्णो आत्मा यस्य जोगामयति आमयति यः योगामयावी स्यात् योगामयावी दिग्योग आमयावी स्याद्यः यो वा कामयेत सर्वमायुः आयुरियामिति तस्मा एतामिष्टिम् अष्टाकपालकं सौम्यम् अष्टाकपालमित्यष्टाकपालम् सौम्यं चरुं वारुणं दशकपालकं सारस्वतं दशकपालमिति दशकपालम् सारस्वतं आज्ञावैष्णवमेकादशकपालम् आज्ञावैष्णवमित्याज्ञावैष्णवम् एकादशकपालमग्नेः एकादशकपालमित्येकादशकपालम् अग्नेरेव एवास्य शरीरं निष्क्रीणाति सोमात् निष्क्रीणाति क्रीणाति सोमाद्रसं वारुणेनैव एवैनं वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति सारस्वतेन वाचं दधात्यग्निः अग्निः सर्वा देवता विष्णुर्यज्ञः यज्ञो देवताभिश्च चैव एवैनं यज्ञेन च विषज्यत्युत यदीतासुर्भवति इतासुरितीतासुः भवति जीवत्येव एव यन्नवम्
नवमैत ऐतद् तन्नवनीतम् नवनीतमभवत् नवनीतमिति नवनीतम् अभवदिति इत्याज्यम् आज्यमवेक्षते ईक्षते रूपम् रूपमेव एवास्य अस्यैतत् एतन्महिमानम् महिमानम् व्याजष्टे व्याजष्टेऽश्विनोः व्याजष्ट इति वि आजष्टे अश्विनोः प्राणः प्राणोऽसि प्राण इति प्राणः असीति इत्याह आश्विनौ अश्विनौ वै देवानां भिषजौ ताभ्यामेव अस्मै भेषजं करोति इन्द्रस्य प्राणः प्राणोऽसि प्राण इति प्राणः असीति इत्याह आहेन्द्रियम् इन्द्रियमेव एतेन दधाति मित्रावरुणयोः प्राणः मित्रावरुणयोरिति मित्रावरुणयोः प्राणोऽसि प्राण इति प्राणः असीति इत्याह आह प्राणापानौ प्राणापानावेव प्राणापानाविति प्राणापानौ एतेन दधाति विश्वेषां देवानां प्राणः प्राणोऽसि प्राण इति प्राणः असीति इत्याह वीर्यमेव एतेन दधाति घृतस्य धारामृतस्य पन्थामिति इत्याह आह यथा यजुरेव यथा यजुरिति यथा यजुः पावमानेन त्वा स्तोमेनेति इत्याह आह प्राणमेव प्राणमिति प्राणम् एतेन दधाति बृहद्रथन्तरयोस्त्वा बृहद्रथन्तरयोरिति बृहद्रथन्तरयोः त्वा स्तोमेनेति इत्याह आहौजः ओज
मात्रया मात्रयेति इत्याह आहात्मानम् आत्मानमेव एवास्मिन् अस्मिन्नेतेन एतेन दधाति तथा ऋत्विजः ऋत्विजः पर्याहुः आहुर्यावन्तः यावन्त एव ऋत्विजः ऋत्विजस्ते एनं विषज्यन्ति ब्रह्मणः ब्रह्मणो हस्तमन्वारभ्य अन्वारभ्येत्यनो आरभ्य पर्याहुः आहुरेकधा एकधैव एकधेत्येकाधा एव यजमान आयुः आयुर्दधति दधति यदेव तस्य तद्धिरण्यात् घृतं निष्पिबति पिबत्यायुः आयुर्वै घृतममृतम् अमृतकं हिरण्यममृतात् अमृतादेव एवायुः निष्पिबति शतमानं भवति शतमानमिति शतमानं भवति शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियायुषि शतेन्द्रिय इति शत इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठति तिष्ठत्यथो खलु अथो इत्यथो खलु यावती मन्येत तावन्मानज्ञः स्यात् तावन्मानमिति तावत् मानम् स्यात् समृद्ध्या इति समृद्ध्यै इममग्ने अग्न आयुषे वर्चसे गृधेति इत्याह आहायुः अस्मिन् वर्चो दधाति विश्वे देवा जरदष्टिर्यथा जरदष्टिरिति जरद अष्टिः यथा सत् असदिति इत्याह आह जरदष्टिमेव जरदष्टिमिति जरद अष्टिम् एवैनं करोत्यग्निः आयुष्मानिति हस्तं गृह्णात्येते एते वै देवा आयुष्मन्तस्ते त एवास्मिन्
अस्मिन् अस्मिन्नायुः आयुर्दधति दधति सर्वं सर्वमायुः आयुरेति एतीत्येति प्रजापतिर्वरुणाय प्रजापतिरिति प्रजापतिः वरुणायाश्वम् अश्वमनयत् अनयत्सः स्वां देवतामार्च्छत् आर्च्छत्सः सपरि पर्यधीर्यत अधीर्यत सः स एदं वारुणं चतुष्कपालमपश्यत् चतुष्कपालमिति चतुः कपालम् अपश्यत्ताम् तन्निः निरवपत् अवपत्तिरः ततो वै सः वरुणपाशादमुच्यत वरुणपाशादिति वरुणपाशात् अमुच्यत वरुणः वरुणो वै वा एतं गृह्णाति यः योऽश्वम् प्रतिगृह्णाति तावतः प्रतिगृह्णातीति प्रतिगृह्णाति यावतोऽश्वान् प्रतिगृह्णीयात् तावतः प्रतिगृह्णीयादिति प्रतिगृह्णीयात् तावतो वारुणान् चतुष्कपालानि चतुष्कपालानि चतुः कपालानि निर्भवेद् वरुणमेव एव स्वेन भागधेयेनेति भागधेयेन उपधावति सः स एवैनं वरुणपाशान् मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति चतुष्कपाला भवन्ति चतुष्कपाला इति चतुः कपालाः भवन्ति चतुष्पादिति चतुः पादे यश्वः अश्वः समृद्ध्या इति समृद्ध्यैः अतिरिक्तमित्यतिरिक्तं निर्वपेद्यमेव प्रतिग्राही भवति प्रतिग्राही भवति यं अध्येति तस्मात् अध्येतीत्यधीयेति तस्मादेव वरुणपाशान्मुच्यते वरुणपाशादिति वरुणपाशात् मुच्यते यद्यपरं प्रतिग्राही स्यात् प्रतिग्राही स्यात् शौर्यमेककपालम् एककपालमित्येककपालम् अनुनिः
निर्वपेद वपेदमुम् अमुमेव एवादित्यम् आदित्यमुच्चारम् उच्चारम् कुरुते उच्चारमित्युच्चारम् कुरुते पः अपोवृथम् अवभृथमित्यवभृथम् अवैजे एत्यप्सु अप्सु वै अप्सित्यपेसु वै वरुणः वरुणः साक्षादेव साक्षादिति साक्षात् एव वरुणमव अवयजते यजते पोनप्त्रियम् अपोनप्त्रियम् चरुम् अपोनप्त्रियमित्यपः नप्त्रियम् चरुम् पुनः पुनरेत्य एत्यनिः इत्य निर्वपेद वपेदप्सुयोनिः अप्सुयोनिर्वै अप्सुयोनिरित्यप्सु योनिः वा अश्वः अश्वस्वा स्वामेव एवैनम् एनयोनिम् योनिम् गमयति सः स एनगु शान्तः शान्त उपतिष्ठते इति तिष्ठते वामिन्द्रावरुणाः इन्द्रावरुणाय तव्या इन्द्रावरुणेतीन्द्रावरुणाः यतव्या तनोस्तया तयेव इममगुंहसः अगुंहसो मुञ्चतय्या इन्द्रावरुणा सहस्या इन्द्रावरुणेतीन्द्रावरुणाः सहस्या रक्षस्या तेजस्या तनोस्तया तयेव इममगुंहसः अगुंहसो मुञ्चतय्यः यो वामिन्द्रावरुणौ इन्द्रावरुणावग्नौ इन्द्रावरुणावितीन्द्रावरुणौ अग्नौ श्रामस्ताम् तं वामेतेन अवयजे यजेयः यो वामिन्द्रावरुणा दिवात्सु इन्द्रावरुणेतीन्द्रावरुणाः दिवात्सु पशुषु दिवात्सु पशुषु चतुष्पात्सु गोष्ठे चतुष्पात्सु गोष्ठे गृहेषु गोष्ठ इति गोष्ठे गृहेष्वप्सु अप्सोषधीषु अप्सिद्यपेषु ओषधीषु वनस्पतिषु श्रामस्तं तं वामेतेन अवयजे यज इन्द्रो वै वा एतस्येन्द्रियेण अपक्रामति वरुणः एनं वरुणपाशेन गृह्णाति वरुणपाशेनेति
पाशेन गृह्णाति पाप्मना पाप्मना गृहीतः गृहीतो भवति भवति यः यः पाप्मना पाप्मना गृहीतः गृहीतः स्यात् स्यात् तस्मै तस्मा एतामैन्द्रावरुणीम् ऐन्द्रावरुणीम् पयस्याम् ऐन्द्रावरुणीमित्यैन्द्रावरुणीम् पयस्याग्निः निर्वपेत् वपेदिन्द्रः इन्द्र अस्मिन्निन्द्रियम् इन्द्रियम् दधाति दधाति वरुणः वरुण एनम् वरुणपाशात् वरुणपाशान् मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति पयस्या भवति भवति पयः पयो हि वै वा एतस्मादपक्रामति अपक्रामत्यथ अपक्रामतीत्यपक्रामति अथैषः एष पाप्मना गृहीतः गृहीतो यत्पयस्या भवति भवति पयः पय एवास्मिन् तया दधाति पयस्यायाम् पुरोडाशमव अवदधाति दधात्यात्मन्वन्दम् आत्मन्वन्दमेव आत्मन्वन्दमित्यात्मन्वन्दम् एवैनम् करोति अथो आयतनवन्तम् अथो विद्यथो आयतनवन्तमेव आयतनवन्तमित्यायतनवन्तम् एव चतुर्धा चतुर्धा ऊहति दिक्षेव एव प्रतिष्ठति पुनः समोहति ऊहति दिग्भ्यः एव दिग्भ्यः अस्मै भेषजम् करोति समोह्येति सम्पूह्य अवद्यति यदि यथा आविद्धम् निष्कृन्दति आविद्धमित्याविद्धम् निष्कृन्दति तादृक् निष्कृन्दतीति निष्कृन्दति तादृगेव तद्यः यो वामिन्द्रावरुणौ इन्द्रावरुणावग्नौ इन्द्रावरुणाविदीन्द्रावरुणौ अग्नौ श्रावस्तम् तं वामेदेन अवयजे यज इति इत्याह दुरिष्ट्या एव दुरिष्ट्या इति दुरिष्ट्याः एवैनम् पाति यः यो वामिन्द्रावरुणाः इन्द्रावरुणान्
इन्द्रावरुणेतीन्द्रा वरुणाः द्विपात्सु पशुषु द्विपात्सिद्धिद्विपात्रेषु पशुषु श्रामः श्रामस्तं तं वामेतेन एतेन वा अवयते यज इति इत्याह आहैतावतीः एतावतीर्वै आपः आप ओषधयः ओषधयो वनस्पतयः वनस्पतयः प्रजाः प्रजाः पशवः प्रजा इति प्रजाः पशव उपजीवनीयाः उपजीवनीयास्ताः उपजीवनीया इत्युपजीवनीयाः ता अस्मै वरुणपाशात् वरुणपाशान् मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चतीति मुञ्चति सप्रत्नवद् प्रत्नवन्नि प्रत्नवदिति प्रत्नवद् निकाव्या काव्येन्द्रम् इन्द्रं वः वो विश्वतः विश्वतस्परि परीन्द्रम् इन्द्रन्नरः नर इति नरः त्वन्नः सोम सोम विश्वतः विश्वतो रक्ष रक्षा राजन् राजन्नघायतः अघायत इत्यघायतः नरिष्ये रिष्ये त्वावतः त्वावतः सखा त्वावत इति त्वावतः सखेति सखा याते ते धामानि धामानि दिवि दिवि या पृथिव्या पृथिव्या या पर्वतेषु पर्वतेष्वोषधीषु ओषधीष्वप्सु अप्सेत्यपसु तेभिर्नः नो विश्वैः विश्वैः सुमनाः सुमना अहेडन् सुमना इति सुमनाः अहेडन् राजन् राजन् सोम सोम प्रति हव्या हव्या गृभाय गृभायेति गृभाय अग्नि सोमा समेतसा अग्नि सोमेत्यग्नि सोमः समेतसा सहूति सवेदसेति सा वेदसा सहूति वनतम् सहूति सहूति वनतं गिरः गिर इति गिरः सन्देवत्रा देवत्रा बभूवसुः देवत्रेति देवत्रा बभूवसुरिति बभूवसुः युवमेतानि एतानि दिवि दिवि रोचनानि रोचनान्यग्निः अग्निश्च च सोम सोमसक्रतु सक्रतु अधत्तम् सक्रतु इति सक्रतु अधत्तमित्यधत्तम् युवगुं सिन्धु सिन्धुगुं रभिषस्ते अभिषस्तेरवद्यात् अभिषस्तेरित्यभिषस्ते अवद्यादग्निसोमौ अग्निसोमावमुञ्चतम् अग्निसोमावित्यग्नि सोमौ अमुञ्चतम् गृभीतान्
गृभीतानिति गृभीतानि अग्निशोमाभिमाम् अग्निशोमावित्यग्ने सोमौ इमरुसो सुमे मे शृणुतम् वृषणा हवम् हवमिति हवम् प्रतिसूक्तानि हर्यतम् सूक्तानीति सूक्तानि हर्यतम् भवतम् दाशुषे मयः मय इति मयः अन्यम् दिवो मातरिष्वा अमत्सादन्यम् परिश्येणः शेनो अद्रेरित्यद्रेः अग्निशोमा ब्रह्मणा अग्निशोमेत्यग्नि सोमा ब्रह्मणा वावृधानोरुम् यज्ञाय चक्रथुरो लोकमिति लोकम् अग्निशोमहविषः अग्निशोमेत्यग्नि सोमा हविषः प्रस्थितस्य वीता प्रस्थितस्य वीतगुं हर्यतम् वृषणा जुषेथामिति जुषेथा सुशर्माणा स्ववसा सुशर्माणेति सुशर्माणा स्ववसा हि स्ववसेति सु अवसा हि भूतमथा धत्तम् यजमानाय संयोः योरिदियोः आप्यायस्व सन्ते तैति ते गणानात्वा गणपतिगो हवामहे गणपतिमिति गणापतिम् हवामहे कविम् कवीनामुपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणस्पते पत आनः शृण्वन्नोतिभिः सीदा ऊतिभिरिद्योतिभिः सादनमिति सादनम् सरिते इज्जनेन सह सविषा सह जन्मना सह पुत्रैर्वाजम् भरते धनानृभिः देवानायः यः पितरमाविवासति श्रद्धामनाः विवासति श्रियकान्ताय कल्याणनिधये श्रीनिवासाय मङ्गलम्
नमो नारायणाय।